विष्णोर्विष्णोरराटमसि रराटमस्यसि रराटगुं रराटमसि विष्णोर्विष्णोरसि रराटगुं रराटमसि विष्णोर्विष्णोरस्यसि विष्णो पृष्ठं पृष्ठं विष्णोरस्यसि विष्णो पृष्ठं विष्णो पृष्ठं पृष्ठं विष्णोर्विष्णो पृष्ठमस्यसि पृष्ठं विष्णो पृष्ठमसि पृष्ठमस्यसि पृष्ठं पृष्ठमसि विष्णोर्विष्णोरसि पृष्ठं पृष्ठमसि विष्णो विष्णोर्विष्णोरस्यसि विष्णोश्न्यत्रे श्न्यत्रे विष्णोरस्यसि विष्णोश्न्यत्रे विष्णोश्न्यत्रे श्न्यत्रे विष्णोर्विष्णोश्न्यत्रे स्थस्थश्न्यत्रे विष्णोर्विष्णोश्न्यत्रे स्थस्थश्न्यत्रे श्न्यत्रे स्थो विष्णोर्विष्णो स्थश्न्यत्रे श्न्यत्रे स्थो विष्णो श्न्यत्रे विष्णोर्विष्णो स्थस्थो विष्णो स्यो स्योर्विष्णो स्थस्थो विष्णो स्यो स्योर्विष्णो स्योरस्यसि स्योर्विष्णोर्विष्णो स्योरसि स्योरस्यसि स्यो स्योरसि विष्णोर्विष्णोरसि स्यो स्योरसि विष्णो विष्णोर्विष्णोरस्यसि विष्णोर्ध्रुवं ध्रुवं विष्णोरस्यसि विष्णोर्ध्रुवं विष्णोर्ध्रुवं ध्रुवं विष्णोर्विष्णोर्ध्रुवमस्यसि ध्रुवं विष्णोर्विष्णोर्ध्रुवमसि ध्रुवमस्यसि ध्रुवं ध्रुवमसि वैष्णवं वैष्णवमसि ध्रुवं ध्रुवमसि वैष्णवं वैष्णवमस्यसि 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 वैष्णवमसि वैष्णवमस्यसि वैष्णवं वैष्णवमसि विष्णवे विष्णवेसि वैष्णवं वैष्णवमसि विष्णवे विष्णवे विष्णवेस्यसि विष्णवे त्वा त्वा विष्णवेस्यसि विष्णवे त्वा विष्णवे विष्णवे त्वा कर्मणे कर्मणे